श्री गणेशाय नमः। श्री परशुराम स्तोत्रम्। कराभ्यां परशुं चापं दधानं रेणुकात्मजं जामदग्न्यं भजे रामं भार्गवं क्षत्रियान्तकम्। नमामि भार्गवं रामं रेणुकाचित्तनन्दनम् मोचितं वार्तिमुत्पात नाशनं छत्रनाशनम् भयार्त स्वजनत्राण तत्परं धर्म तत्परं गतगर्वप्रियं शूरं जमदग्निसुतं मतं वशीकृतमहादेवं दृप्तभूपकुलान्तकं तेजस्विनं कार्तवीर्यनाशनं भवनाशनं परशुं दक्षिणे हस्ते वामे च दधतं धनुः रम्यं भृगुकुलोत्तंसं घनश्यामं मनोहरं शुद्धं बुद्धं महाप्रज्ञा पंडितं रणपण्डितं रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनं मार्गणाशोषिताभ्यंसं पावनं चिरजीवनं य एतानि जपेद् राम नामानि सकृति भवेत्। कराभ्यां परशुं चापं दधानं रेणुकात्मजं जामदग्न्यं भजे रामं भार्गवं क्षत्रियान्तकम्। नमामि भार्गवं रामं रेणुकाचित्तनन्दनं मोचितं वार्तिमुत्पात नाशनं छत्रनाशनं भयार्त स्वजनत्राण तत्परं धर्म तत्परं गतगर्वप्रियं शूरं जमदग्निसुतं मतं वशीकृतमहादेवं दृप्तभूपकुलान्तकं तेजस्विनं कार्तवीर्यनाशनं भवनाशनं परशुं दक्षिणे हस्ते वामे च दधतं धनुः रम्यं भृगुकुलोत्तंसं घनश्यामं मनोहरं शुद्धं बुद्धं महाप्रज्ञा पंडितं रणपण्डितं रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनं मार्गणाशोषिताभ्यंसं पावनं चिरजीवनं य एतानि जपेद् राम नामानि सकृति भवेत्। कराभ्यां परशुं चापं दधानं रेणुकात्मजं जामदग्न्यं भजे रामं भार्गवं क्षत्रियान्तकम्। नमामि भार्गवं रामं रेणुकाचित्तनन्दनं मोचितं वार्तिमुत्पात नाशनं छत्रनाशनं भयार्त स्वजनत्राण तत्परं धर्म तत्परं गतगर्वप्रियं शूरं जमदग्निसुतं मतं वशीकृतमहादेवं दृप्तभूपकुलान्तकं तेजस्विनं कार्तवीर्यनाशनं भवनाशनं परशुं दक्षिणे हस्ते वामे च दधतं धनुः रम्यं भृगुकुलोत्तंसं घनश्यामं मनोहरं शुद्धं बुद्धं महाप्रज्ञा पंडितं रणपण्डितं रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनं मार्गणाशोषिताभ्यंसं पावनं चिरजीवनं य एतानि जपेद् राम नामानि सकृति भवेत्। कराभ्यां परशुं चापं दधानं रेणुकात्मजं जामदग्न्यं भजे रामं भार्गवं क्षत्रियान्तकम्। नमामि भार्गवं रामं रेणुकाचित्तनन्दनं
मोचितं वार्तिमुत्पात नाशनं क्षत्रनाशनं भयार्थ स्वजनत्राण तत्परं धर्म तत्परं गतगर्वप्रियं शूरं जमदग्निसुतं मतं वशीकृतमहादेवं दृप्तभूपकुलान्तकं तेजस्विनं कार्तवीर्य नाशनं भवनाशनं परशुं दक्षिणे हस्ते वामे च ददतं धनुः रम्यं भृगुकुलोत्तंसं घनश्यामं मनोहरं शुद्धं बुद्धं महाप्रज्ञा पंडितं रणपंडितं रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनं मार्गणाशोषिताभ्यंसं पावनं चिरजीवनं य एतानि जपेद् राम नामानि सकृति भवेत् कराभ्यां परशुं चापं दधानं रेणुकात्मजं जामदग्न्यं भजे रामं भार्गवं क्षत्रियान्तकं नमामि भार्गवं रामं रेणुकाचित्तनन्दनं मोचितं वार्तिमुत्पात नाशनं क्षत्रनाशनं भयार्थ स्वजनत्राण तत्परं धर्म तत्परं गतगर्वप्रियं शूरं जमदग्निसुतं मतं वशीकृतमहादेवं दृप्तभूपकुलान्तकं तेजस्विनं कार्तवीर्य नाशनं भवनाशनं परशुं दक्षिणे हस्ते वामे च ददतं धनुः रम्यं भृगुकुलोत्तंसं घनश्यामं मनोहरं शुद्धं बुद्धं महाप्रज्ञा पंडितं रणपंडितं रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनं मार्गणाशोषिताभ्यंसं पावनं चिरजीवनं य एतानि जपेद् राम नामानि सकृति भवेत् कराभ्यां परशुं चापं दधानं रेणुकात्मजं जामदग्न्यं भजे रामं भार्गवं क्षत्रियान्तकं नमामि भार्गवं रामं रेणुकाचित्तनन्दनं मोचितं वार्तिमुत्पात नाशनं क्षत्रनाशनं भयार्थ स्वजनत्राण तत्परं धर्म तत्परं गतगर्वप्रियं शूरं जमदग्निसुतं मतं वशीकृतमहादेवं दृप्तभूपकुलान्तकं तेजस्विनं कार्तवीर्य नाशनं भवनाशनं परशुं दक्षिणे हस्ते वामे च ददतं धनुः रम्यं भृगुकुलोत्तंसं घनश्यामं मनोहरं शुद्धं बुद्धं महाप्रज्ञा पंडितं रणपंडितं रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनं मार्गणाशोषिताभ्यंसं पावनं चिरजीवनं य एतानि जपेद् राम नामानि सकृति भवेत्।